प्रातस्मरणम्। ब्रह्मनाद। कराग्रे वसते लक्ष्मीः करमध्ये सरस्वती। कराग्रे वसते लक्ष्मीः करमध्ये सरस्वती। करमूले तु गोविन्दः प्रभाते करदर्शनम्। समुद्रवसने देवि पर्वतस्तनमण्डले। विष्णुपत्नि नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। ब्रह्मा मुरारिस्त्रिपुरान्तकारी भानुः भूमिसुतो बुधश्च। गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यसुरिपिङ्गलौ च। सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त। भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। पृथ्वी सगन्धा सरसास्तथापः स्पर्शी च वायुर्ज्वलनं च तेजः। नभः सशब्दं महता सहैव कुर्वन्तु सर्वे मम सुप्रभातम्। प्रातःस्मरणमेतद्यो विदित्वादरतः पठेत् स सम्यक् धर्मनिष्ठः स्यात् संस्मृताखंड भारतः। भारत माता की जय।